मित्राणि, नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं दशमपाठस्य चतुर्थं भागं पठामः। अस्मिन् भागे अपि विधिलिङ्लकारस्य विषये पठामः। अधुना विधिलिङ्लकारस्य क्रियापदानि स्वीकृत्य रिक्तस्थानानां पूर्तिं कुर्वन्तु। यस्मिन् रिक्तस्थाने यत् क्रियापदं पूरणीयं तस्य धातोः निर्देशः अग्रे कृतः अस्ति। प्रथमं वाक्यम् अस्ति छात्राः सदा सत्यं कोष्ठके वद इति धातुः प्रदत्तः अस्ति। छात्राः इति पदं बहुवचने अस्ति, अतः रिक्तस्थाने अपि वद धातोः प्रथमपुरुषस्य बहुवचनं वदेयुः इत्येव आगच्छति। तर्हि वाक्यं भवति छात्राः सदा सत्यं वदेयुः। द्वितीयं वाक्यम् अस्ति सः भोजने शयने श्रवणे सर्वत्र संयमम्। अस्मिन् वाक्ये संयमस्य आचरणं कर्तुं निर्देशः अस्ति, अतः विधिलिङ्लकारस्य प्रयोगः करणीयः भवति। चर् धातोः विधिलिङ्लकारे प्रथमपुरुषे एकवचने किं रूपं भवति? चरेत् इति रूपं भवति। अधुना आ इति उपसर्गम् अपि आरम्भे योजयन्तु। आचरेत् इति क्रियापदं भवति। समग्रं वाक्यम् एवं भवति सः भोजने शयने श्रवणे सर्वत्र संयमम् आचरेत्। अग्रिमं वाक्यम् अस्ति मानवः अभिवादनशीलः वृद्धोपसेवी। अस्मिन् वाक्ये कस्यचित् मानवस्य कृते उपदेशः क्रियमाणः अस्ति, अतः अस् धातोः विधिलिङ्लकारस्य क्रियापदस्य आवश्यकता अस्ति। अस् धातोः विधिलिङ्लकारे प्रथमपुरुषे एकवचने स्यात् इति क्रियापदं भवति। एतत् क्रियापदं रिक्तस्थाने पूरयित्वा वाक्यं निर्मामः। मानवः अभिवादनशीलः वृद्धोपसेवी स्यात्। अग्रिमं वाक्यम् अस्ति विद्यार्थी गुरुप्रियः भवितुम्। अस्मिन् वाक्ये अपि विद्यार्थिनः कृते उपदेशः अस्ति, अतः रिक्तस्थाने यत् धातोः विधिलिङ्लकारस्य क्रियापदम् आवश्यकम् अस्ति। यत् धातोः विधिलिङ्लकारे किं क्रियापदं भवेत्? यतेत् इति खलु? नैव, यतेत् इति न भवति, अपितु यतेता इति भवति। किमर्थं यतेता इति एव भवति? उपरि कोष्टके यत् इति धातोः अग्रे किं लिखितम् अस्ति? आ इति लिखितम् अस्ति। आ इत्यस्य कः अर्थः भवति? आ अर्थात् आत्मनेपदम्। अर्थात् यत् इति धातुः आत्मनेपदे एव भवति। यतेत् अनन्तरं यतेता इति अनयोः क्रियापदयोः मध्ये कश्चन भेदः अस्ति वा? यतेत् इति रूपे अन्ते अकारः नास्ति। यतेता इत्यत्र तु सर्वान्ते अकारः अस्ति। आत्मनेपदे तु प्रथमपुरुषे एकवचने सर्वान्ते अकारः भवति, अतः यतेता इति रूपमेव रिक्तस्थाने आगच्छति। विद्यार्थी गुरुप्रियः भवितुं
यतेत इति सम्पूर्णं वाक्यं भवति। अन्तिमं वाक्यम् अस्ति सज्जनानामेव सङ्गतिम्। अस्मिन् वाक्ये अपि उपदेशः अस्ति यत् सर्वदा सज्जनानामेव सङ्गतिः करणीया। अतः रिक्तस्थले कृ धातोः कुर्यात् इति विधिलिङ्लकारस्य क्रियापदं पूरयामः। सज्जनानामेव सङ्गतिं कुर्यात् इति वाक्यं भवति। मित्राणि, एतावत्पर्यन्तं वयं पञ्चलकारान् पठितवन्तः। तत्र क्रमशः लट्, लङ्, लृट्, लोट्, विधिलिङ् च इति एते लकाराः सन्ति। अधुना वयं सर्वेषां लकाराणां प्रयोगं कुर्मः। अहम् एकां कथां लिखामि। एतस्यां कथायां क्रियापदानि न सन्ति। कथायां यानि क्रियापदानि पूरणीयानि सन्ति तानि क्रियापदानि अहम् एकस्यां मञ्जूषायां लिखामि। कुत्र किं क्रियापदं स्थापनीयम् इति भवन्तः विचिन्त्य अपूर्णां कथां पूर्णां कुर्वन्तु। मञ्जूषायाम् इमानि क्रियापदानि सन्ति: अकथयन्, स्वपिति, वसति स्म, करोति, शक्नुमः, कुरु, अयच्छत्, अचिन्तयत्, मारयेयं, ताडयति, आगच्छत्, अवदत्, शृणोषि, यास्यामि, कुर्याम्। अधुना कथायाः आरम्भं करोमि। तत्र प्रथमं वाक्यम् अस्ति एकस्मिन् देवालये ताम्रचूडः नाम परिव्राजकः। मञ्जूषातः रिक्तस्थाने किं पदं पूरयितुं शक्नुमः? वाक्यं दृष्ट्वा किं चिन्तयन्ति भवन्तः? ताम्रचूडः देवालये किं कर्तुं शक्नोति? सः देवालये वासं कर्तुं शक्नोति। तर्हि अधुना ध्यानेन मञ्जूषां पश्यन्तु। वाससम्बन्धी क्रियापदं किमस्ति? वसति स्म इति अस्ति। इदानीं वाक्यं भवति एकस्मिन् देवालये ताम्रचूडः नाम परिव्राजकः वसति स्म। कथायाः अग्रिमं वाक्यम् अस्ति स च प्रत्यहं भिक्षाटनं कृत्वा जीविकानिर्वाहम्। अत्र करोति इति क्रियापदं पूरयामः। स च प्रत्यहं भिक्षाटनं कृत्वा जीविकानिर्वाहं करोति इति वाक्यं भवति। तृतीयं वाक्यं भवति ताम्रचूडः सर्वां भिक्षां भिक्षापात्रे निधाय नागदन्ते अवलम्ब्य रात्रौ। अधिकतया जनाः रात्रौ किं कुर्वन्ति? जनाः रात्रौ निद्रां कुर्वन्ति। ताम्रचूडः अपि रात्रौ निद्रां करोति। निद्रासम्बन्धि क्रियापदं मञ्जूषायां किमस्ति? स्वपिति इति क्रियापदम् अस्ति। एतत् क्रियापदं रिक्तस्थाने पूरयामः। तदा वाक्यं भवति ताम्रचूडः सर्वां भिक्षां भिक्षापात्रे निधाय नागदन्ते अवलम्ब्य रात्रौ स्वपिति। अग्रिमं वाक्यम् अस्ति अथ एकदा मूषकः स्वस्वामिनं स्वामिन्। वाक्ये वयं पश्यामः यत् स्वामिन् इति सम्बोधनपदम् अस्ति। अत्र के सम्बोधनं कुर्वन्ति? मूषकाः सम्बोधनं कुर्वन्ति। सम्बोधनं कर्तुं मुखात् कश्चन शब्दः कथनीयः भवति न वा?
सत्यं कथनीयः भवति। अतः मूषकाः किं कथितवन्तः? स्वामिन् इति मूषकाः कथितवन्तः। कथितवन्तः अर्थात् कथनं कृतवन्तः। कथनसम्बन्धि क्रियापदं मञ्जूषायां किमस्ति? अकथयन् इति अस्ति। एतदेव क्रियापदं रिक्तस्थाने पूरयित्वा वाक्यं लिखामः। अथ एकदा मूषकाः स्वस्वामिनम् अकथयन्। स्वामिन्। अग्रे वाक्यम् अस्ति वयं भिक्षां भक्षयितुं न। सर्वे मूषकाः कनिष्ठाः सन्ति। नागदन्ते भिक्षायाः पात्रं स्थापितम् अस्ति। पात्रे भिक्षा अस्ति। मूषकाः तु कनिष्ठाः सन्ति, परन्तु भिक्षायाः पात्रम् उन्नतम् अस्ति। पात्रं प्रति आरोहणं कर्तुं मूषकाः न शक्नुवन्ति। अतः पश्यन्तु, शक्नुवन्ति इति एतादृशं पदं मञ्जूषायां किमस्ति? शक्नुमः इति पदम् अस्ति। वयं भिक्षां भक्षयितुं न शक्नुमः इति वाक्यं भवति। अधुना मूषकाः वदन्ति यत् भवान् तत्र आरोढुं समर्थः, अतः कृपाम्। अत्र मूषकाः स्वामिनः कृते कृपां कर्तुं वदन्ति। किमपि कार्यं वक्तुं वयं कृ धातोः प्रयोगं कुर्मः। मञ्जूषायां कृ धातोः क्रियापदद्वयम् अस्ति। एकं कुर्याम्, अपरं च कुरु इति। कुरु इति पदं रिक्तस्थाने पूरयामः। भवान् तत्र आरोढुं समर्थः, अतः कृपां कुरु इति वाक्यं भवति। अग्रे मूषकाणां स्वामी किं कृतवान् इति पश्यामः। मूषकः भिक्षापात्रं समारुह्य मूषकेभ्यः भिक्षान्नं। मूषकाणां स्वामी भिक्षापात्रे आरोहणं कृतवान्। सः भिक्षापात्रात् भिक्षान्नं सर्वेभ्यः मूषकेभ्यः दत्तवान्। दत्तवान् इत्यत्र दाण् धातुः अपि भवति। जानन्ति वा, दाण् धातोः लङ्लकारे प्रथमपुरुषे किं क्रियापदं भवति? अयच्छत् इति क्रियापदं भवति। मञ्जूषायां पश्यन्तु, अयच्छत् इति क्रियापदम् अस्ति वा? आम्, सत्यम् अस्ति। एतत् पदं रिक्तस्थाने पूरयामः। मूषकः भिक्षापात्रं समारुह्य मूषकेभ्यः भिक्षान्नम् अयच्छत्। अग्रे किं जातम् इति पश्यामः। परिव्राजकः कथम् एतं मूषकं? परिव्राजकः मूषकं दृष्टवान्। दृष्ट्वा चिन्तनं कृतवान्। पश्यन्तु, मञ्जूषायां चिन्तनसम्बन्धी किमपि क्रियापदम् अस्ति वा? सत्यम्, अचिन्तयत् इति अस्ति। तर्हि प्रथमे रिक्तस्थाने एतत् क्रियापदं पूरयामः। परिव्राजकः अचिन्तयत् इति अर्थं वाक्यं भवति। जानन्ति वा, ताम्रचूडः परिव्राजकः किमचिन्तयत्? सः अचिन्तयत् यत् कथम् एतस्य मूषकस्य मारणं कर्तव्यम्। पश्यन्तु, मारणसम्बन्धी किं क्रियापदम् अस्ति मञ्जूषायाम्? मारयेयम् इति क्रियापदम् अस्ति। अतः परिव्राजकः अचिन्तयत् कथम् एतं मूषकं मारयेयम्। अग्रे किं भवति इति शृण्वन्तु। सः जर्जरवंशम् आनीय पुनः पुनः, सः अर्थात् परिव्राजकः
जर्जरवंशम् अर्थात् पुरातनवंशम् आनीय पुनः पुनः ताडनं करोति। ताम्रचूडः पुनः पुनः कस्य कृते ताडनं करोति? सः मूषकाणां कृते ताडनं करोति। तर्हि पश्यन्तु, मञ्जूषां ताडनसम्बन्धी किमपि पदम् अस्ति वा? ताडयति इति अस्ति। रिक्तस्थाने पूरयामः। सः जर्जरवंशम् आनीय पुनः पुनः ताडयति इति वाक्यं भवति। ताडयति इति क्रियापदं कस्मिन् लकारे भवति? लट्लकारे भवति। अग्रिमं वाक्यं पश्यन्तु। एकदा तस्य मित्रं तत्र। एकवारं ताम्रचूडस्य एकं मित्रं तत्र आगतवान्। आगतवान् अर्थात् आगमनं कृतवान्। आगमनं कृतवान् इति अर्थे मञ्जूषायां किं पदम् अस्ति इति पश्यामः। एवं मञ्जूषायाम् आगच्छत् इति क्रियापदम् अस्ति। एतत् पदं रिक्तस्थाने पूरयामः। एकदा तस्य मित्रं तत्र आगच्छत् इति वाक्यं भवति। आगच्छत् इति क्रियापदं कस्मिन् लकारे भवति? आगच्छत् इति लङ्लकारस्य क्रियापदं भवति। मित्रं किं कृतवान् इति चेत् सः परिव्राजकम् अर्थात् सः परिव्राजकम् उक्तवान्। उक्तवान् अर्थात् कथनं कृतवान्। मञ्जूषायां पश्यन्तु, कथनसम्बन्धीनि कानि कानि पदानि सन्ति? अकथयन् इति अवदत् इति च पदद्वयम् अस्ति। अकथयन् इति पदं तु वयं पूर्वमेव रिक्तस्थाने पूरितवन्तः। अतः अधुना अवदत् इति पदं रिक्तस्थाने पूरयामः। सः परिव्राजकम् अवदत् इति क्रियापदं भवति। अवदत् इति लङ्लकारस्य क्रियापदम् अस्ति। यदि त्वं मद्वचनं न, तर्हि अहम् अन्यत्र। यदि त्वं मम वचनस्य श्रवणं न करोषि, तर्हि अहम् अन्यत्र गमनं करोमि। मञ्जूषायां श्रवणसम्बन्धिपदं शृणोषि इति अस्ति। अतः प्रथमे रिक्तस्थाने शृणोषि इति क्रियापदं पूरयामः। शृणोषि इति लृट्लकारस्य क्रियापदम् अस्ति। अग्रे मित्रं वदति यत् अहम् अन्यत्र गमनं करोमि इति। मञ्जूषायां गमनसम्बन्धिपदं यास्यामि इति भवति। यास्यामि अर्थात् गमनं करिष्यामि। यास्यामि इति दृट्लकारस्य क्रियापदम् अस्ति। यदि त्वं मद्वचनं न शृणोषि, तर्हि अहम् अन्यत्र यास्यामि इति वाक्यं भवति। अधुना अन्तिमं वाक्यं पश्यामः। परिव्राजकः उवाच, मा एवं वद, अहं मूषकेण त्रस्तः किम्? अधुना मञ्जूषायाम् एकमेव क्रियापदम् अस्ति, कुर्याम् इति। अहं मूषकेण त्रस्तः किं कुर्याम् इति वाक्यं भवति। कुर्याम् इति क्रियापदं विधिलिङ्लकारे भवति। अस्माभिः अधीतम्। मित्राणि, एतावत्पर्यन्तं वयं विधिलिङ्लकारस्य विविधान् अर्थान् पठितवन्तः। अस्माभिः क्रमशः पठितं यत् सम्भावनायां विधिलिङ्लकारः भवति। यथा सम्भवतः अहं विदेशं गच्छेयम्। औचित्ये विधिलिङ्लकारः भवति। यथा उद्याने अवकरं मा क्षिपेत्। उपदेशे विधिलिङ्लकारः भवति। यथा सत्यं ब्रूयात्। इच्छार्थे विधिलिङ्लकारः भवति। यथा भवान् शीघ्रं
नीरोगः भवेत्। विध्यर्थे च विधिलिङ्लकारः भवति। यथा निर्दोषं न दण्डयेत् इति। मित्राणि, एतावता विधिलिङ्लकारस्य प्रयोगः कथं कर्तव्यः इति वयं सामान्यतया ज्ञातवन्तः। दशमस्य अभ्यासस्य अन्तिमः भागः अत्र समाप्तः भवति। अग्रिमे अभ्यासे नूतनं विषयं स्वीकृत्य पुनः पठिष्यामः। धन्यवादः।